अथ सत्संगदीक्षा। स्वामिनारायणः साक्षादक्षरपुरुषोत्तमः सर्वेभ्यः परमां शान्तिम् आनन्दं सुखमर्पयेत्। देहोऽयं साधनं मुक्तेर्न भोगमात्रसाधनम्। दुर्लभो नश्वरश्चायं वारं वारं न लभ्यते। लौकिको व्यवहारस्तु देहनिर्वाहहेतुकः। नैव स परमं लक्ष्यम् अस्य मनुष्यजन्मनः। नाशाय सर्वदोषाणां ब्रह्मस्थितेरवाप्तये। कर्तुं भगवतो भक्तिम् अस्य देहस्य लम्भनम्। सर्वमिदं हि सत्सङ्गाल्लभ्यते निश्चितं जनैः। अतः सदैव सत्सङ्गः करणीयो मुमुक्षुभिः। सत्सङ्गः स्थापितस्तस्माद्दिव्योऽयं परब्रह्मणा। स्वामिनारायणेनेह साक्षादेवावतीर्य च। सत्सङ्गस्यास्य विज्ञानं मुमुक्षूणां भवेदिति। शास्त्रं सत्सङ्गदीक्षेति शुभाशयाद्विरच्यते। सत्यस्य स्वात्मनः सङ्गः सत्यस्य परमात्मनः। सत्यस्य च गुरोः सङ्गः सच्छास्त्राणां तथैव च। विज्ञातव्यमिदं सत्यं सत्सङ्गस्य हि लक्षणम्। कुर्वन्नेवं विधं दिव्यं सत्सङ्गं स्यात् सुखी जनः। दीक्षेति दृढसङ्कल्पः सश्रद्धं निश्चयोचलः। सम्यक् समर्पणं प्रीत्या निष्ठाव्रतं दृढाश्रयः। शास्त्रेऽस्मिन् ज्ञापिता स्पष्टम् आज्ञोपासनपद्धतिः। परमात्मपरब्रह्म सहजानन्ददर्शिता। सत्सङ्गाधिकृतः सर्वे सुखाधिकारिणः। सर्वैर्हा ब्रह्मविद्यायां नार्यश्चैव नरास्तथा। नैव न्यूनाधिकत्वं स्यात् सत्सङ्गे लिङ्गभेदतः। स्वस्वमर्यादया सर्वे भक्त्या मुक्तिं समाप्नुयुः। सर्ववर्णगताः सर्वा नार्यः सर्वे नरास्तथा। सत्सङ्गे ब्रह्मविद्यायां मोक्षे सदाधिकारिणः। न न्यूनाधिकता कार्या वर्णाधारेण कर्हिचित्। त्यक्त्वा स्ववर्णमानं च सेवाकार्यामिथः समैः। जात्या नैव महान् कोऽपि नैव न्यूनस्तथा यतः। जात्या क्लेशो न कर्तव्यः सुखं सत्सङ्गमाचरेत्। सर्वेऽधिकारिणो मोक्षे गृहिणस्त्यागिनोऽपि च। न न्यूनाधिकता तत्र सर्वे भक्ता यतः प्रभोः। स्वामिनारायणेनन्यदृढपरमभक्तये। गृहीत्वाश्रयदीक्षाया मन्त्रं सत्सङ्गमाप्नुयात्। आश्रयदीक्षामन्त्रश्चैवं विधः। धन्योऽस्मि पूर्णकामोऽस्मि निष्पापो निर्भयः सुखी। अक्षरगुरुयोगेन स्वामिनारायणाश्रयात्। आश्रयेत् सहजानन्दं हरिं ब्रह्माक्षरं तथा। गुणातीतं गुरुं प्रीत्या मुमुक्षुः स्वात्ममुक्तये। काष्ठजां द्विगुणां मालां कण्ठे सदैव धारयेत्। सत्सङ्गं हि समाश्रित्य सत्सङ्गनियमांस्तथा। गुरुं ब्रह्मस्वरूपं तु विना न सम्भवेद्भवे।
तत्त्वतो ब्रह्मविद्यायाः साक्षात्कारो हि जीवने नोत्तमो निर्विकल्पश्च निश्चयः परमात्मनः न स्वात्मब्रह्मभावोऽपि ब्रह्माक्षरं गुरुं विना नैवापि तत्त्वतो भक्तिः परमानन्दप्रापणम् नापि त्रिविधतापानां नाशो ब्रह्म गुरुं विना अतः समाश्रयेन्नित्यं प्रत्यक्षमक्षरं गुरुं सर्वसिद्धिकरं दिव्यं परमात्मानुभावकम् सर्वं दुर्व्यसनं त्याज्यं सर्वैः सत्सङ्गिभिः सदा अनेकरोगदुःखानां कारणं व्यसनं यतः सुराभङ्गातमालादि यद्यद्भवेद्धिमादकम् तद्भक्षयेत्पिबेन्नैव धूम्रपानमपि त्यजेत् परित्याज्यं सदा द्यूतं सर्वैः सर्वप्रकारकम् त्यक्तव्यो व्यभिचारश्च नारीभिः पुरुषैस्तथा मांसं मत्स्यं तथाण्डानि भक्षयेयुर्न कर्हिचित् पलाण्डुं लशुनं हिङ्गुन च सत्सङ्गिनो जनाः पातव्यं गालितं पेयं जलं दुग्धादिकं तथा खाद्यं पानमशुद्धं यद्गृह्णीयाद्वस्तु तन्न हि चौर्यं न कर्हिचित् कार्यं सत्सङ्गमाश्रितैर्जनैः धर्मार्थमपि नो कार्यं चोरकार्यं तु कर्हिचित् नैवान्यस्वामिकं ग्राह्यं तदनुज्ञां विना स्वयं पुष्पफलाद्यपि वस्तु सूक्ष्मचौर्यं तदुच्यते मनुष्याणां पशूनां वा मत्पुणादेश्च पक्षिणां केषाञ्चिज्जीवजन्तूनां हिंसाकार्या न कर्हिचित् अहिंसा परमो धर्मो हिंसा त्वधर्मरूपिणी श्रुतिस्मृत्यादिशास्त्रेषु स्फुटमेवं प्रकीर्तितम् यागार्थमप्यजादीनां निर्दोषाणां हि प्राणिनां हिंसनं नैव कर्तव्यं सत्सङ्गिभिः कदाचन यागादिके च कर्तव्ये सिद्धान्तं साम्प्रदायिकम् अनुसृत्य हि कर्तव्यं हिंसारहितमेव तत् मत्वापि यज्ञशेषं च वापि देवनिवेदितं मांसं कदापि भक्ष्यं न सत्सङ्गमाश्रितैर्जनैः कस्यापि ताडनं नैव करणीयं कदाचन अपशब्दापमानादिसूक्ष्महिंसापि नैव च सत्ता कीर्तिधनद्रव्यस्त्रीपुरुषादिकाप्तये मानेर्ष्याक्रोधतश्चापि हिंसां नैव समाचरेत् मनसा वचसा वापि कर्मणा हिंसने कृते तत्स्थितो दुःख्यते नूनं स्वामिनारायणो हरिः आत्मघातोऽपि हिंसैव न कार्योतः कदाचन पतनगलबन्धाद्यैर्विषभक्षादिभिस्तथा दुःखलज्जाभयक्रोधरोगाद्यापत्तिकारणात् धर्मार्थमपि कश्चिद्दिहन्यान्न स्वं न वा परम् तीर्थेऽपि नैव कर्तव्य आत्मघातो मुमुक्षुभिः नैवापि मोक्षपुण्याप्तिभावात् कार्यः स तत्र च भगवान् सर्वकर्तास्ति दयालुः सर्वरक्षकः स एव नाशकः सर्वसङ्कटानां सदा मम भगवान् कुरुते यद्विहितार्थमेव तत्सदा
प्रारब्धं मे तदिच्छैव स एव तारको मम। नूनं नङ्क्ष्यन्ति मे विघ्नाः पापदोषाश्च दुर्गुणाः। नूनं प्राप्स्याम्यहं शान्तिमानन्दं परमं सुखम्। यतो मां मिलितः साक्षादक्षरपुरुषोत्तमः। निश्चयेन तरिष्यामि दुःखजातं हि तद्बलात्। विचार्यैवं बलं रक्षेद्नाश्रितो निर्बलो भवेत्। आनन्दितो भवेन्नित्यं भगवद्बलवैभवात्। स्थीवनं मलमूत्रादिविसर्जनं स्थलेषु च शास्त्रलोकनिषिद्धेषु न कर्तव्यं कदाचन। शुद्धिः सर्वविधा पाल्या बाह्या चाभ्यन्तरा सदा। शुद्धिप्रियः प्रसीदेच्च शुद्धिमतिजने हरिः। सत्सङ्गिभिः प्रबोद्धव्यं पूर्वं सूर्योदयात् सदा। ततः स्नानादिकं कृत्वा धर्तव्यं शुद्धवस्त्रकम्। पूर्वस्यामुत्तरस्यां वा दिशि कृत्वा मुखं ततः। शुद्धासनोपविष्टः सन्नित्यपूजां समाचरेत्। प्रभुपूजोपयुक्तेन चन्दनेनोर्ध्वपुण्ड्रकम्। भाले हि तिलकं कुर्यात् कुङ्कुमेन च चन्द्रकम्। उरसि हस्तयोश्चन्द्रं तिलकं चन्दनेन च। स्वामिनारायणं मन्त्रं जपन् कुर्यात् गुरुं स्मरन्। केवलं चन्द्रकः स्त्रीभिः कर्तव्यस्तिलकं न हि। कुङ्कुमद्रव्यतो भाले स्मरन्तीभिर्हरिं गुरुम्। ततः पूजाधिकाराय भक्तः सत्सङ्गमाश्रितः। कुर्यादात्मविचारं च प्रतापं चिन्तयन् हरेः। अक्षरमहमित्येवं भक्त्या प्रसन्नचेतसा। पुरुषोत्तमदासोऽस्मि मन्त्रमेतं वदेच्छुचिम्। अक्षरब्रह्मरूपत्वं स्वस्यात्मनि विभावयेत्। कुर्याच्च मानसीं पूजां शान्त एकाग्रचेतसा। हरिर्ब्रह्म गुरुश्चैव भवतो मोक्षदायकौ। तयोरेव हि कर्तव्यं ध्यानं मानसपूजनम्। स्थापयेच्चित्रमूर्तिश्च शुचिवस्त्रोपरि ततः। दर्शनं स्याद्यथा सम्यक् तथा हि भक्तिभावतः। मध्ये तु स्थापयेत्तत्र ह्यक्षरपुरुषोत्तमौ। स्वामिनं हि गुणातीतं महाराजं च तत्परम्। प्रमुखस्वामिपर्यन्तं प्रत्येकगुरुमूर्तयः। प्रस्थाप्याः सेवितानां च प्रत्यक्षं मूर्तयः स्वयम्। आह्वानश्लोकमुच्चार्य हरिं च गुरुमाह्वयेत्। हस्तौ बद्ध्वा नमस्कारं कुर्याद्धिदासभावतः। आह्वानमन्त्रश्चैवं विधः। उत्तिष्ठ सहजानन्द श्रीहरे पुरुषोत्तम। गुणातीताक्षरब्रह्मन्नुत्तिष्ठ कृपया गुरो। आगम्यतां हि पूजार्थमागम्यतां मदात्मतः। सान्निध्याद्दर्शनाद्दिव्यात् सौभाग्यं वर्धते मम। मालामावर्तयेन्मन्त्रं स्वामिनारायणं जपन्। महिम्ना दर्शनं कुर्वन् मूर्तीनां स्थिरचेतसा। एकपादोत्थितो भूत्वा मालामावर्तयेत्ततः। तपस ऊर्ध्वहस्तः सन् कुर्वाणो मूर्तिदर्शनम्।
ततः सञ्चिन्तयन् कुर्यादक्षरपुरुषोत्तमम् व्यापकं सर्वकेन्द्रं च प्रतिमानां प्रदक्षिणाः साष्टाङ्गादण्डवत्कार्याः प्रणामाः पुरुषैस्ततः नारीभिस्तूपविश्यैव पञ्चाङ्गादासभावतः प्रणामो दण्डवच्चैकः क्षमायाचनपूर्वकम् भक्तद्रोहनिवारार्थं कार्योऽधिको हि प्रत्यहम् दिव्यभावेन भक्त्या च तदनुप्रार्थयेज्जपन् स्वामिनारायणं मन्त्रं शुभसङ्कल्पपूर्तये भक्तितः पूजयित्वैवमक्षरपुरुषोत्तमम् पुनरागममन्त्रेण प्रस्थापयेन्निजात्मनि पुनरागमनमन्त्रश्चैवं विधः भक्त्यैव दिव्यभावेन पूजा ते समनुष्ठिता गच्छाथ त्वं मदात्मानमक्षरपुरुषोत्तम ततः सत्सङ्गदार्ढ्याय शास्त्रं पठ्यं च प्रत्यहम् आदेशाश्चोपदेशाश्च यत्र सन्ति हरेर्गुरोः तदनुप्रणमेद्भक्तानादरान्नम्रभावतः एवं पूजां समाप्यैव कुर्यात् स्वव्यावहारिकम् भोज्यं नैव न पेयं वा विना पूजां जलादिकम् प्रवासगमने चापि पूजां नैव परित्यजेत् वार्धक्येन च रोगाद्यैरन्यापद्धेतु न तथा पूजार्थमसमर्थश्चेत्तदान्यैः कारयेत् सताम् स्वीयपूजा स्वतन्त्रा तु सर्वैरक्ष्या गृहे पृथक् जन्मनो दिवसादेव पूजा ग्राह्या स्वसन्ततेः भक्तिप्रार्थनसत्सङ्गहेतुना प्रतिवासरम् सुन्दरं मन्दिरं स्थाप्यं सर्वैः सत्सङ्गिभिर्गृहे प्रस्थाप्यौ विधिवत्तस्मिन्नक्षरपुरुषोत्तमौ गुरवश्च गुणातीता भक्त्या परम्परागताः प्रातः प्रतिदिनं सायं सर्वैः सत्सङ्गिभिर्जनैः आरार्तिक्यं विधातव्यं सस्तुतिगृहमन्दिरे उच्चैः स्वरैर्जय स्वामिनारायणेति भक्तितः सतालिवादनं गेयं स्थिरेण चेतसा तदा यैव रसवती पक्वा मन्दिरे तां निवेदयेत् उच्चार्य प्रार्थनं भक्त्या ततः प्रसादितं जमेत् हरयेनर्प्य न ग्राह्यमन्नफलजलादिकम् शुद्धौ शङ्कितमन्नादिनाद्यान्नेषे निवेदयेत् कीर्तनं वा जपं कुर्यात् स्मृत्यादि वा यथा रुचि गृहमन्दिरमास्थाय भावतः स्थिरचेतसा सम्भूय प्रत्यहं कार्यागृहसभा गृहस्थितैः कर्तव्यं भजनं गोष्ठी शास्त्रपाठादि तत्र च शुद्धोपासनभक्तिं हि पोषयितुं च रक्षितुं भक्तिं मन्दिरनिर्माणरूपां प्रावर्तयद्धरिः तथैवाज्ञापयामास सेवार्थं हरिणा सह तस्य चोत्तमभक्तस्य तस्यैवैवाक्षरस्य च वर्तत उत्तमो भक्तो ब्रह्म भगवतोऽक्षरम् नित्यं मायापरं नित्यं हरिसेवारतं यतः मन्दिराणां हि निर्माणं तदाज्ञामनुसृत्य च
दिव्यानां क्रियते भक्त्या सर्वकल्याणहेतुना पुरुषोत्तममूर्त्या तन्मध्यखण्डे यथाविधि सहितं स्थाप्यते मूर्तिरक्षरस्यापि ब्रह्मणः एवमेव गृहाद्येषु कृतेषु मन्दिरेष्वपि मध्ये प्रस्थाप्यते नित्यं साक्षरः पुरुषोत्तमः प्रातः सायं यथा कालं सर्वसत्सङ्गिभिर्जनैः निकटं मन्दिरं गम्यं भक्त्या दर्शाय प्रत्यहम् यथा स्वधर्मरक्षा स्यात् तथैव वस्त्रधारणम् सत्सङ्गि नरनारीभिः करणीयं हि सर्वदा सत्सङ्गदृढतार्थं हि सभार्थमन्तिके स्थितम् गन्तव्यं प्रतिसप्ताहं मन्दिरं वापि मण्डलं स्वामिनारायणः साक्षादक्षराधिपतिर्हरिः परमात्मा परब्रह्म भगवान् पुरुषोत्तमः स एकः परमोपास्य इष्टदेवो हि नः सदा तस्यैव सर्वदा भक्तिः कर्तव्यानन्यभावतः साक्षात् ब्रह्माक्षरं स्वामी गुणातीतः सनातनम् तस्य परम्पराद्यापि ब्रह्माक्षरस्य राजते गुणातीतसमारब्धपरम्परा प्रतिष्ठितः प्रकटाक्षरब्रह्मैकः सम्प्रदायेऽस्ति नो गुरुः एक एवेष्टदेवो नः एक एव गुरुस्तथा एकश्चैवापि सिद्धान्त एवं नः एकता सदा सिद्धान्तं सुविजानीयादक्षरपुरुषोत्तमम् ब्रह्मविद्यात्मकं दिव्यं वैदिकं च सनातनम् जीवस्तथेश्वरश्चैव माया ब्रह्माक्षरं तथा परब्रह्मेति तत्त्वानि भिन्नानि पञ्च सर्वदा नित्यान्यथ च सत्यानि विज्ञेयानि मुमुक्षुभिः स्वामिनारायणेनैवं सिद्धान्तितं स्वयं स्फुटम् तेषु मायापरौ नित्यमक्षरपुरुषोत्तमौ जीवानामीश्वराणां च मुक्तिस्तद्यो गतो भवेत् परमात्मा परब्रह्म परं ब्रह्माक्षरात् सदा ब्रह्मापि सेवते तं च दासभावेन सर्वदा सर्वकर्ता च साकारः सर्वोपरि सदा हरिः मुमुक्षूणां विमोक्षाय प्रकटो वर्तते सदा ब्रह्माक्षरगुरुद्वारा भगवान् प्रकटः सदा सहितः सकलैश्वर्यैः परमानन्दमर्पयन् प्रीतिः कार्यात्मबुद्धिश्च ब्रह्माक्षरे गुरौ दृढा प्रत्यक्षभगवद्भावात् सेव्योऽध्येयः स भक्तितः स्वामिनारायणो मन्त्रो दिव्यश्चालौकिकः शुभः जप्योऽयं सकलैर्भक्तैर्दत्तोऽयं हरिणा स्वयम् अक्षरं ब्रह्म विज्ञेयं मन्त्रे स्वामीति शब्दतः नारायणेति शब्देन तत्परः पुरुषोत्तमः स्वामिनारायणेनेह सिद्धान्तोऽयं प्रबोधितः गुरुभिश्च गुणातीतैर्दिगन्तेऽयं प्रवर्तितः यज्ञपुरुषदासेन स्थापितो मूर्तिमत्तया गुरुचरित्रग्रन्थेषु पुनरयं दृढायितः प्रमुखगुरुणा योऽयं स्वीयाक्षरैः स्थिरीकृतः स
साक्षाद्गुरोः प्रसङ्गेन लभ्यतेऽयं हि जीवने। अयमेव स सिद्धान्तो मुक्तिप्रदः सनातनः। उच्यते दर्शनं दिव्यमक्षरपुरुषोत्तमम्। सिद्धान्तं परमं दिव्यमेतादृशं विचिन्तयन् सत्सङ्गं निष्ठया कुर्यादानन्दोत्साहपूर्वकम्। निजात्मानं ब्रह्मरूपं देहत्रयविलक्षणं विभाव्योपासनं कार्यं सदैव परब्रह्मणः। अक्षराधिपतिर्भक्तिं सधर्मामाचरेत् सदा। धर्मेण रहितां नैव भक्तिं कुर्यात् कदाचन। भक्तिं वाग्ज्ञानमालम्ब्य नैवाधर्मं चरेज्जनः। अपि पर्वविशेषं वालम्ब्य नाधर्ममाचरेत्। भङ्गासुरादिपानं वाद्यूतादिक्रीडनं तथा। गालिदानादिकं नैव पर्वस्वपि समाचरेत्। परस्माद्ब्रह्मणोऽन्यस्मिन्नक्षरात् ब्रह्मणस्तथा। प्रीत्यभावो हि वैराग्यमङ्गं भक्तेः सहायकम्। निन्दालज्जाभयापद्भ्यः सत्सङ्गं न परित्यजेत्। स्वामिनारायणं देवं तद्भक्तिं कर्हि चिद्गुरुं। सेवा हरेश्च भक्तानां कर्तव्या शुद्धभावतः। महद्भाग्यं ममास्तीति मत्वा स्वमोक्षहेतुना। नेयो न व्यर्थतां कालः सत्सङ्गं भजनं विना। आलस्यं च प्रमादादिपरित्याज्यं हि सर्वदा। कुर्याद्धि भजनं कुर्वन् क्रिया आज्ञानुसारतः। क्रियाबन्धः क्रियाभारः क्रियामानस्ततो न हि। सेवया कथया स्मृत्या ध्यानेन पठनादिभिः। सुफलं समयं कुर्याद् भगवत्कीर्तनादिभिः। स्वदुर्गुणानपाकर्तुं सम्प्राप्तुं सद्गुणांस्तथा। सत्सङ्गाश्रयणं कार्यं स्वस्य परममुक्तये। प्रसन्नतां समावाप्तुं स्वामिनारायणप्रभोः। गुणातीतगुरूणां च सत्सङ्गमाश्रयेत् सदा। अहो इहैव नः प्राप्तावक्षरपुरुषोत्तमौ। तत्प्राप्तिगौरवान्नित्यं सत्सङ्गानन्दमाप्नुयात्। सेवा भक्तिकथाध्यानतपो यात्रादिसाधनम्। मानतो दम्भतो नैव कार्यं नैवेर्ष्यया तथा। स्पर्धया द्वेषतो नैव न लौकिकफलेच्छया। श्रद्धया शुद्धभावेन कार्यं प्रसन्नताधिया। दृश्यो न मानुषो भावो भगवति तथा गुरौ। मायापरौ यतो दिव्यावक्षरपुरुषोत्तमौ। विश्वासः सुदृढीकार्यो भगवति तथा गुरौ। निर्बलत्वं परित्याज्यं धार्यं धैर्यं हरेर्बलम्। कार्यं लीलाचरित्राणां स्वामिनारायणप्रभोः। श्रवणं कथनं पाठो मननं निदिध्यासनं। प्रसङ्गः परया प्रीत्या ब्रह्माक्षरगुरोः सदा। कर्तव्यो दिव्यभावेन प्रत्यक्षस्य मुमुक्षुभिः। ब्रह्माक्षरे गुरौ प्रीतिर्दृढैवास्ति हि साधनम्। ब्रह्मस्थितेः परिप्राप्तेः साक्षात्कारस्य च प्रभोः।
ब्रह्मगुणसमावाप्त्यै परब्रह्मानुभूतये ब्रह्मगुरोः प्रसङ्गानां कर्तव्यं मननं सदा मनसा कर्मणा वाचा सेव्यो गुरुहरिः सदा कर्तव्या तत्र प्रत्यक्षनारायणस्वरूपधीः शृणुयान्न वदेन्नापि वार्तां हीनां बलेन च बलपूर्णां सदा कुर्याद्वार्तां सत्सङ्गमास्थितः वार्ताकार्या महिम्नो हि ब्रह्म परमब्रह्मणोः तत्सम्बन्धवतां चापि सस्नेहमादरात् सदा सत्सङ्गेषु सुहृद्भावो दिव्यभावस्तथैव च अक्षरब्रह्मभावश्च विधातव्यो मुमुक्षुणा परमात्मपरब्रह्म स्वामिनारायणप्रभोः ब्रह्माक्षरस्वरूपस्य गुणातीतगुरोस्तथा तदर्पितस्य दिव्यस्य सिद्धान्तस्य च सर्वदा भक्तानां तच्छ्रितानां च पक्षोग्राह्यो विवेकतः आज्ञां भगवतो नित्यं ब्रह्मगुरोश्च पालयेत् ज्ञात्वा तदनुवृत्तिं च तामेवानुसरेत् दृढम् तदाज्ञां पालयेत् सद्य आलस्यादिविहाय च सानन्दोत्साहमाहात्म्यं तत्प्रसादधिया सदा अन्तर्दृष्टिश्च कर्तव्या प्रत्यहं स्थिरचेतसा किं कर्तुमागतोऽस्मिह किं कुर्वेऽहमिहेति च सम्प्राप्याक्षररूपत्वं भजेयं पुरुषोत्तमम् प्रत्यहं चिन्तयेदेवं स्वीयलक्ष्यमतन्द्रितः कर्तायं सर्वहर्तायं सर्वोपरि नियामकः प्रत्यक्षमिह लब्धो मे स्वामिनारायणो हरिः अत एवास्मि धन्योऽहं परमभाग्यवानहम् कृतार्थश्चैव निःशङ्को निश्चिन्तोऽस्मि सदा सुखी एवं प्राप्तेर्महिम्नश्च प्रत्यहं परिचिन्तनम् प्रभोः प्रसन्नतायाश्च कार्यं स्थिरेण चेतसा देहत्रयत्र्यवस्थातो ज्ञात्वा भेदं गुणत्रयात् स्वात्मनो ब्रह्मणैकत्वं प्रतिदिनं विभावयेत् प्रत्यहमनुसन्धेया जगतो नाशशीलता स्वात्मनो नित्यता चिन्त्या सच्चिदानन्दरूपता भूतं यच्च भवद्यच्च यदेवाग्रे भविष्यति सर्वं तन्मे हितायैव स्वामिनारायणेच्छया प्रार्थनं प्रत्यहं कुर्याद्विश्वासभक्तिभावतः गुरोर्ब्रह्मस्वरूपस्य स्वामिनारायणप्रभोः मानेर्ष्याकामक्रोधादिदोषावेगो भवेत्तदा अक्षरमहमित्यादिशान्तमना विचिन्तयेत् मया सह सदैवास्ति सर्वदोषनिवारकः स्वामिनारायणः साक्षादेवं बलं च धारयेत् स्वधर्मं पालयेन्नित्यं परधर्मं परित्यजेत् स्वधर्मो भगवद्गुर्वोराज्ञायाः परिपालनम् तदाज्ञां यत्परित्यज्य क्रियते स्वमनोधृतं परधर्मः स विज्ञेयो विवेकिभिर्मुमुक्षुभिः सत्सङ्गनियमाद्यद्धिविरुद्धं धर्मलोपकम्
फलदमपि नाचर्यं भवेद्यद्भक्तिबाधकम् आदरेण प्रणामैश्च मधुरवचनादिभिः यथोचितं हि सम्मान्या वृद्धा ज्ञानवयोगुणैः सदैवादरणीया हि विद्वद्वरिष्ठशिक्षकाः यथाशक्ति च सत्कार्याः साधुवादादिकर्मणा जनसम्बोधनं कुर्याद्यथा कार्यगुणादिकम् संवर्धयेत्तदुत्साहं यथाशक्तिषु कर्मसु सत्यां वदेद्धितां चैव वदेद्वाणीं प्रियां तथा मिथ्यारोप्योपवादो न कस्मिंश्चित् कर्हिचिज्जने न वदेत् कुत्सितां वाचमपशब्दकलङ्कितां श्रोतृदुःखकरीं निन्द्यां कठोरां द्वेषगर्भिणीम् असत्यं न वदेत् क्वापि वदेत् सत्यं हितावहम् सत्यमपि वदेन्नैव यत् स्यादन्याहितावहम् अन्यावगुणदोषादिवार्तां कदापि नोच्चरेत् तथा कृते त्वशान्तिः स्यादप्रीतिश्च हरेर्गुरोः अत्यन्तावश्यके नूनं परिशुद्धेन भावतः सत्यप्रोक्तौ न दोषः स्यादधिकारवतां पुरः आचारो वा विचारो वा तादृक्कार्यो न कर्हिचित् अन्येषामहितं दुःखं येन स्यात् क्लेशवर्धनम् सुहृद्भावेन भक्तानां शुभगुणगणान् स्मरेत् न ग्राह्यो वगुणस्तेषां द्रोहः कार्यो न सर्वथा सुखेनोच्छृङ्खलो भूयाद्दुःखेनोद्वेगमाप्नुयात् स्वामिनारायणेच्छातः सर्वं प्रवर्तते यतः विवादः कलहो वापि नैव कार्यः कदाचन वर्तितव्यं विवेकेन रक्ष्या शान्तिश्च सर्वदा वचने वर्तने क्वापि विचारे लेखने तथा कठोरतां भजेन्नैव जनः कोऽपि कदाचन सेवां मातुः पितुः कुर्याद्गृही सत्सङ्गमाश्रितः प्रतिदिनं नमस्कारं तत्पादेषु निवेदयेत् श्वशुरः पितृवत्सेव्यो वध्वा श्वश्रुश्च मातृवत् स्वपुत्रीवत् स्नुषा पाल्या श्वश्र्वापि श्वशुरेण च सम्पाल्याः पुत्रपुत्र्यश्च सत्सङ्गशिक्षणादिना अन्ये सम्बन्धिनः सेव्या यथाशक्ति च भावतः गृहे हि मधुरां वाणीं वदेद्वाचं त्यजेत्कटुं कमपि पीडितं नैव प्रकुर्याद्मलिनाशयात् मिलित्वा भोजनं कार्यं गृहस्थैः स्वगृहे मुदा अतिथिर्हि यथाशक्ति सम्भाव्य आगतो गृहं मरणादिप्रसङ्गेषु कथा भजनकीर्तनं कार्यं विशेषतः स्मार्यो ह्यक्षरपुरुषोत्तमः पुत्री पुत्रात्मिका स्वस्य संस्कार्या सन्ततिः सदा सत्सङ्गदिव्यसिद्धान्तैः सदाचारैश्च सद्गुणैः सत्सङ्गशास्त्रपाठाद्यैर्गर्भस्थामेव सन्ततिं संस्कुर्यात् पूरयन्निष्ठामक्षरपुरुषोत्तमे कुदृष्ट्या पुरुषैर्नैव स्त्रियो दृश्याः कदाचन एवमेव कुदृष्ट्या च स्त्रीभिर्दृश्या न पुरुषाः स्वीयपत्नीतराभिस्तु रहसि वसनं सह
आपत्कालं विना क्वापि न कुर्युर्गृहिणो नराः तथैव न हि नार्योऽपि तिष्ठेयुः स्वपतितरैः पुरुषैः साकमेकान्ते ह्यापत्तिसमयं विना नरः समीपसम्बन्धहीनां स्त्रियं स्पृशेन्न हि नैव स्पृशेत्तथा नारी तादृशं पुरुषान्तरम् आपत्कालेऽन्यरक्षार्थं स्पर्शे दोषो न विद्यते अन्यथा नियमः पाल्या अनापत्तौ तु सर्वदा अश्लीलं यत्र दृश्यं स्याद्धर्मसंस्कारनाशकम् नाटकचलचित्रादि तन्न पश्येत् कदाचन मनुष्यो व्यसनीयः स्याद्निर्लज्जो व्यभिचारवान् तस्य संगो न कर्तव्यः सत्सङ्गमाश्रितैर्जनैः संगश्चारित्र्यहीनायाः करणीयो न हि स्त्रियाः स्त्रीभिः स्वधर्मरक्षार्थं पाल्याश्च नियमा दृढम् न तादृक्शृणुयाद्वाचं गीतं ग्रन्थं पठेन्न च पश्येन्न तादृशं दृश्यं यस्मात् कामविवर्धनं धनद्रव्यधरादीनां सदा दानप्रदानयोः नियमालेखसाक्ष्यादेः पालनीया अवश्यतः प्रसङ्गे व्यवहारस्य सम्बन्धिभिरपि स्वकैः लेखादिनियमः पाल्याः सकलैराश्रितैर्जनैः न कार्यो व्यवहारश्च दुष्टैर्जनैः सह क्वचित् दीनजनेषु भाव्यं च सत्सङ्गिभिर्दयान्वितैः लौकिकं त्वविचार्यैव सहसा कर्मणाचरेत् फलादिकं विचार्यैव विवेकेन तदाचरेत् लुञ्चा कदापि न ग्राह्या कैश्चिदपि जनैरिह नैव कार्यो व्ययो व्यर्थः कार्यः स्वायानुसारतः कर्तव्यं लेखनं सम्यक् स्वस्यायस्य व्ययस्य च नियमाननुसृत्यैव प्रशासनकृतान् सदा स्वायाद्धिदशमो भागो विंशोऽथवा स्वशक्तितः अर्प्यः सेवाप्रसादार्थं स्वामिनारायणप्रभोः स्वोपयोगानुसारेण प्रकुर्यात् सङ्ग्रहं गृही अन्नद्रव्यधनादीनां कालशक्त्यनुसारतः अन्नफलादिभिश्चैव यथाशक्तिजलादिभिः पालिताः पशुपक्ष्याद्याः सम्भाव्या हि यथोचितम् धनद्रव्यधरादीनां प्रदानादानयोः पुनः विश्वासहननं नैव कार्यं न कपटं तथा प्रदातुं कर्मकारिभ्यः प्रतिज्ञातं धनादिकम् यथा वाचं प्रदेयं तद्नूनं देयं कदाचन नैव विश्वासघातं हि कुर्यात् सत्सङ्गमाश्रितः पालयेद्वचनं दत्तं प्रतिज्ञातं न लङ्घयेत् प्रशास्ता पालयेद्धर्मान् नियताये सुशासने लोकानां भरणं पुष्टिं कुर्यात् संस्काररक्षणं स्वास्थ्यशिक्षणसंरक्षा विद्युदन्नजलादिकैः सुव्यवस्था विधातव्या सर्वाभ्युदयहेतुना गुणसामर्थ्यरुच्यादिविदित्वैव जनस्य तु तदुचितेषु कार्येषु योजनीयो विचार्य सः
शक्या भगवतो यत्र भक्तिः स्वधर्मपालनम् तस्मिन् देशे निवासो हि करणीयः सुखेन च विद्याधनादिकं प्राप्तुं देशान्तरं गतेऽपि च सत्सङ्गमादरात् तत्र कुर्यान्नियमपालनम् यद्देशे हि स्ववासः स्यात् तद्देशनियमाश्च ये सर्वथा पालनीयास्ते तत्प्रशासनसम्मताः सञ्जाते देशकालादेर्वैपरीत्येतु धैर्यतः अन्तर्भजेत सानन्दमक्षरपुरुषोत्तमम् आपत्काले तु सम्प्राप्ते स्वीयवासस्थले तदा तं देशं हि परित्यज्य स्थेयं देशान्तरे सुखम् कार्यं बालैश्च बालाभिर्बाल्याद्विद्याभिप्रापणम् दुराचारः कुसङ्गश्च त्याज्यानि व्यसनानि च उत्साहादादरात् कुर्यात् स्वाभ्यासं स्थिरचेतसा व्यर्थतां न नयेत् कालं विद्यार्थी व्यर्थकर्मसु बाल्यादेव दृढीकुर्यात् सेवा विनम्रतादिकम् निर्बलतां भयं चापि नैव गच्छेत् कदाचन बाल्यादेव हि सत्सङ्गं कुर्यात् भक्तिं च प्रार्थनां कार्या प्रतिदिनं पूजा पित्रोः पञ्चाङ्गवन्दना विशेषसंयमः बाल्यः कौमार्ये यौवने तथा अयोग्यस्पर्शदृश्याद्यास्त्याज्याः शक्तिविनाशकाः सत्फलोन्नायकं कुर्यादुचितमेव साहसं न कुर्यात् केवलं यद्धि स्वमनोलोकरञ्जकम् नियतोद्यमकर्तव्येनालस्यमाप्नुयात् क्वचित् श्रद्धां प्रीतिं हरौ कुर्यात् पूजां सत्सङ्गमन्वहम् सङ्गोत्र बलवान् लोके यथा सङ्गं हि जीवनम् सतां सङ्गमतः कुर्यात् कुसङ्गं सर्वथा त्यजेत् कामासक्तो भवेद्यो हि कृतघ्नो लोकवञ्चकः पाखण्डी कपटी यश्च तस्य सङ्गं परित्यजेत् हरेस्तदवताराणां खण्डनं विदधाति यः उपास्ते खण्डनं यश्च कुरुते परमात्मनः साकृतिकं परब्रह्ममनुते यो निराकृति तस्य सङ्गो न कर्तव्यस्तादृग्ग्रन्थान् पठेन्न हि खण्डनं मन्दिराणां यो मूर्तीनां कुरुते हरेः सत्याहिंसादिधर्माणां तस्य सङ्गं परित्यजेत् गुर्वाश्रयविरोधी यो वैदिकशास्त्रखण्डकः भक्तिमार्गविरोधी स्यात् तस्य सङ्गं न चाचरेत् बुद्धिमानपि लोके स्याद्व्यावहारिककर्मसु न सेव्यो भक्तिहीनश्चेच्छास्त्रपारङ्गतोऽपि वा श्रद्धामेव तिरस्कृत्य ह्याध्यात्मिकेषु केवलं पुरस्करोति यस्तर्कं तत्सङ्गमाचरेन्न हि सत्सङ्गेऽपि कुसङ्गो योऽज्ञेयः सोऽपि मुमुक्षुभिः तत्सङ्गश्च न कर्तव्यो हरिभक्तैः कदाचन हरौ गुरौ च प्रत्यक्षे मनुष्यभावदर्शनः शिथिलो नियमे यश्च न तस्य सङ्गमाचरेत् भक्तेषु दोषदृष्टिः स्यादवगुणैकभाषकः
मनस्वी यो गुरुद्रोही न च तत्सङ्गमाचरेत् सत्कार्यनिन्दको यश्च सच्छास्त्रनिन्दको जनः सत्सङ्गनिन्दको यश्च तत्सङ्गमाचरेन्न हि वचनानां श्रुतेर्यस्य निष्ठाया भञ्जनं भवेत् गुरौ हरौ च सत्सङ्गे तस्य सङ्गं परित्यजेत् भवेद्यो दृढनिष्ठावानक्षरपुरुषोत्तमे दृढभक्तिर्विवेकी च कुर्यात् तत्सङ्गमादरात् हरेर्गुरोश्च वाक्येषु शङ्का यस्य न विद्यते विश्वासुर्बुद्धिमान् यश्च कुर्यात् तत्सङ्गमादरात् आज्ञायाः पालने नित्यं सोत्साहं तत्परो दृढः निर्मानः सरलो यश्च कुर्यात् तत्सङ्गमादरात् हरेर्गुरोश्चरित्रेषु दिव्येषु मानुषेषु यः सस्नेहं दिव्यतादर्शी कुर्यात् तत्सङ्गमादरात् तत्परोऽन्यगुणग्राहे विमुखो दुर्गुणोक्तितः सुहृद्भावी च सत्सङ्गे कुर्यात् तत्सङ्गमादरात् लक्ष्यं यस्यैकमात्रं स्याद्गुरुहरिप्रसन्नता आचारेऽपि विचारेऽपि कुर्यात् तत्सङ्गमादरात् स्वसम्प्रदायग्रन्थानां यथाशक्ति यथा रुचि संस्कृते प्राकृते वापि कुर्यात् पठनपाठने स्वामिवार्ताः पठेन्नित्यं तथैव वचनामृतं गुणातीतगुरूणां च चरितं भावतः पठेत् उपदेशाश्चरित्राणि स्वामिनारायणप्रभोः गुणातीतगुरूणां च सत्सङ्गिनां हि जीवनम् अतस्तच्छ्रवणं कुर्याद्मननं निदिध्यासनं महिम्ना श्रद्धया भक्त्या प्रत्यहं शान्तचेतसा साम्प्रदायिकसिद्धान्तबाधकरं हि यद्वचः पठ्यं श्रव्यं न मन्तव्यं संशयोत्पादकं च यत् स्वामिनारायणे भक्तिं परां दृढयितुं हृदि गुरुहरेः समादेशाच्चातुर्मास्ये व्रतं चरेत् चान्द्रायणोपवासादिर्मन्त्रजपः प्रदक्षिणाः कथाश्रुतिर्दण्डवच्च प्रणामा अधिकास्तदा इत्येवमादिरूपेण श्रद्धया प्रीतिपूर्वकं हरिप्रसन्नतां प्राप्तुं विशेषां भक्तिमाचरेत् सम्प्रदायस्य शास्त्राणां पठनं पाठनं तदा यथा रुचि यथा शक्ति कुर्याद् नियमपूर्वकं सर्वैः सत्सङ्गिभिः कार्याः प्रीतिं वर्धयितुं हरौ उत्सवा भक्तिभावेन हर्षेणोल्लासतस्तथा जन्ममहोत्सवा नित्यं स्वामिनारायणप्रभोः ब्रह्माक्षरगुरूणां च कर्तव्या भक्तिभावतः हरेर्गुरोर्विशिष्टानां प्रसङ्गानां दिनेषु च सत्सङ्गिभिर्यथाशक्तिकार्याः पर्वोत्सवा जनैः सवाद्यं कीर्तनं कार्यं पर्वोत्सवेषु भक्तितः महिम्नश्च कथावार्ता करणीया विशेषतः चैत्रशुक्लनवम्यां हि कार्यं श्रीरामपूजनं कृष्णाष्टम्यां तु कर्तव्यं श्रावणे कृष्णपूजनं
शिवरात्रौ हि कर्तव्यं पूजनं शङ्करस्य च। गणेशं भाद्रशुक्लायां चतुर्थ्यां पूजयेत्तथा। मारुतिमाश्विने कृष्णचतुर्दश्यां हि पूजयेत्। मार्गे मन्दिरसम्प्राप्तौ तद्देवं प्रणमेद्धृदा। विष्णुश्च शङ्करश्चैव पार्वती च गजाननः। दिनकरश्च पञ्चैतामान्याः पूज्या हि देवताः। परिरक्षेद्दृढां निष्ठामक्षरपुरुषोत्तमे। तथापि नैव कर्तव्यं देवतान्तरनिन्दनम्। धर्मा वा सम्प्रदाया वा येऽन्ये तदनुयायिनः। न ते द्वेष्या न ते निन्द्या आदर्तव्याश्च सर्वदा। मन्दिराणि च शास्त्राणि सन्तस्तथा कदाचन। न निन्द्यास्ते हि सत्कार्या यथाशक्ति यथोचितम्। संयमनोपवासादि यद्यत्तपः समाचरेत्। प्रसादाय हरेस्तत्तु भक्त्यर्थमेव केवलम्। एकादश्या व्रतं नित्यं कर्तव्यं परमादरात्। तद्दिनेनैव भोक्तव्यं निषिद्धं वस्तु कर्हिचित्। उपवासे दिवा निद्रां प्रयत्नतः परित्यजेत्। दिवसनिद्रया नश्येदुपवासात्मकं तपः। स्वामिनारायणेनेह स्वयं यद्धि प्रसादितम्। गुरुभिश्चाक्षरब्रह्मस्वरूपैर्यत्प्रसादितम्। तेषां स्थानविशेषाणां यात्रां कर्तुं य इच्छति। तद्यात्रां स जनः कुर्याद्यथाशक्ति यथा रुचि। अयोध्यां मथुरां काशीं केदारं बदरीं व्रजेत्। रामेश्वरादितीर्थं च यथाशक्ति यथा रुचि। मर्यादा पालनीयैव सर्वैर्मन्दिरमागतैः। नार्यो नैव नरैः स्पृश्या नारीभिश्च नरास्तथा। नियममनुसृत्यैव सत्सङ्गस्य तु मन्दिरे। वस्त्राणि परिधेयानि स्त्रीभिः पुंभिश्च सर्वदा। गच्छेद्यदा दर्शनार्थं भक्तजनो हरेर्गुरोः। रिक्तेन पाणिना नैव गच्छेत्तदा कदाचन। आदित्यचन्द्रयोर्ग्राहकाले सत्सङ्गिभिः समैः। परित्यज्य क्रियाः सर्वाः कर्तव्यं भजनं हरेः। निद्रां च भोजनं त्यक्त्वा तदैकत्रोपविश्य च। कर्तव्यं ग्राहमुक्त्यन्तं भगवत्कीर्तनादिकम्। ग्राहमुक्तौ सवस्त्रं हि कार्यं स्नानं समैर्जनैः। त्यागिभिश्च हरिः पूज्यो देयं दानं गृहस्थितैः। जन्मनो मरणस्यापि विधयः सूतकादयः। सत्सङ्गरीतिमाश्रित्य पाल्याः श्राद्धादयस्तथा। प्रायश्चित्तमनुष्ठेयं जाते त्वयोग्यवर्तने। परमात्मप्रसादार्थं शुद्धेन भावतस्तदा। आपत्काले तु सत्येव ह्यापदो धर्ममाचरेत्। अल्पापत्तिं महापत्तिं मत्वा धर्मं न सन्त्यजेत्। आपत्तौ कष्टदायां तु रक्षा स्वस्य परस्य च। यथैव स्यात् तथा कार्यं रक्षता भगवद्बलम्। आपत्तौ प्राणनाशिन्यां प्राप्तायां तु विवेकिना।
गुर्वादेशानुसारेण प्राणान् रक्षेत् सुखं वसेत्। सत्सङ्गरीतिमाश्रित्य गुर्वादेशानुसारतः परिशुद्धेन भावेन सर्वैः सत्सङ्गिभिर्जनैः देशं कालमवस्थां च स्वशक्तिमनुसृत्य च आचारो व्यवहारश्च प्रायश्चित्तं विधीयताम्। जीवनमुन्नतिं याति धर्मनियमपालनात्। अन्यश्चापि सदाचारपालने प्रेरितो भवेत्। भूतप्रेतपिशाचादिर्भयं कदापि नाप्नुयात्। इदृक्षङ्कः परित्यज्य हरिभक्तः सुखं वसेत्। शुभाशुभप्रसङ्गेषु महिमसहितं जनः पवित्रं सहजानन्दनामावलिं पठेत्तथा कालो वा कर्म वा माया प्रभवेन्नैव कर्हिचित्। अनिष्टकरणे नूनं सत्सङ्गाश्रयशालिनाम् अयोग्यविषयाश्चैवमयोग्यव्यसनानि च आशङ्काः सम्परित्याज्याः सत्सङ्गमाश्रितैः सदा। नैव मन्येत कर्तृत्वं कालकर्मादिकस्य तु मन्येत सर्वकर्तारमक्षरपुरुषोत्तमम्। विपत्तिषु धरेद्धैर्यं प्रार्थनं यत्नमाचरेत्। भजेत दृढविश्वासमक्षरपुरुषोत्तमे। त्यागाश्रमेच्छुना दीक्षाग्राह्या ब्रह्माक्षरात् गुरोः। ब्रह्मचर्यं सदा सर्वैः पाल्यं त्यागिभिरष्टधा। धनं तु त्यागिभिस्त्याज्यं रक्ष्यं स्वीयतया न च। स्पृश्यं नैवापि वित्तं च त्यागिभिस्तु कदाचन। त्यागिभिः प्रीतिवृद्ध्यर्थमक्षरपुरुषोत्तमे। निष्कामत्वं सदाधार्यं निर्लोभत्वं सदैव च। निस्वादत्वं सदाधार्यं निस्नेहत्वं तथैव च। निर्मानत्वं सदाधार्यमन्ये च त्यागिनो गुणाः। स्वात्मब्रह्मैकतां प्राप्य स्वामिनारायणो हरिः। सर्वदा भजनीयो हि त्यागिभिर्दिव्यभावतः। त्यागो न केवलं त्यागस्त्यागो भक्तिमयस्त्वयम्। परित्यागो ह्ययं प्राप्तुमक्षरपुरुषोत्तमम्। आज्ञोपासनसिद्धान्ताः सर्वजीवहितावहाः। दुःखविनाशका एते परमसुखदायकाः। एतच्छास्त्रानुसारेण यः प्रीत्या श्रद्धया जनः आज्ञोपासनयोर्दार्ढ्यं प्रकुर्यात् स्वस्य जीवने। हरेः प्रसन्नतां प्राप्य तत्कृपाभाजनो भवेत्। जीवन्नेव स्थितिं ब्राह्मीं शास्त्रोक्तामाप्नुयात् स च। धर्मैकान्तिकसंसिद्धिमाप्नुते दिव्यमक्षरम्। शाश्वतं भगवद्धाम मुक्तिमात्यन्तिकं सुखम्। अक्षरब्रह्मसाधर्म्यं सम्प्राप्य दासभावतः। पुरुषोत्तमभक्तिर्हि मुक्तिरात्यन्तिकी मता। संक्षिप्यात्र कृतं ह्येवमाज्ञोपासनवर्णनम्। तद्विस्तरं विजानीयात् साम्प्रदायिकशास्त्रतः। एतत् सत्सङ्गदीक्षेति शास्त्रस्य प्रतिवासरम्। कार्यः सत्सङ्गिभिः पाठ एकाग्रचेतसा जनैः।
पठने चासमर्थैस्तु श्रव्यं तत्प्रीतिपूर्वकम् आचरितुं च कर्तव्यः प्रयत्नः श्रद्धया तथा परमात्मा परं ब्रह्म स्वामिनारायणो हरिः सिद्धान्तं स्थापयामास ह्यक्षरपुरुषोत्तमम् गुरवश्च गुणातीताश्चक्रुस्तस्य प्रवर्तनम् विरचितमिदं शास्त्रं तत्सिद्धान्तानुसारतः कृपयैवावतीर्णोऽत्र मुमुक्षुमोक्षहेतुना परब्रह्मदयालुर्हि स्वामिनारायणो भुवि सकलाश्रितभक्तानां योगक्षेमौ तथा वहत् व्यधात् सद्विविधं श्रेय आमुष्मिकं तथैहिकम् सर्वत्रैवाभिवर्षन्तु सदा दिव्याः कृपाशिषः परमात्मपरब्रह्म स्वामिनारायणप्रभोः सर्वेषां सर्वदुःखानि तापत्रयमुपद्रवाः क्लेशास्तथा विनश्येयुरज्ञानं संशयाभयम् भगवत्कृपया सर्वे स्वास्थ्यं निरामयं सुखम् प्राप्नुवन्तु परां शान्तिं कल्याणं परमं तथा न कश्चित् कस्यचित् कुर्याद्द्रोहं द्वेषं तथा जनः सेवन्तामादरं सर्वे सर्वदैव परस्परं सर्वेषां जायतां प्रीतिर्दृढा निष्ठा च निश्चयः विश्वासो वर्धतां नित्यमक्षरपुरुषोत्तमे भवन्तु बलिनः सर्वे भक्ताश्च धर्मपालने आप्नुयुः सहजानन्दपरात्मनः प्रसन्नताम् प्रशान्तैर्जायतां युक्तो मनुष्यैर्धर्मशालिभिः संसारः साधनाशीलैरध्यात्ममार्गसंस्थितैः ऐक्यं मिथः सुहृद्भावो मैत्रीकारुण्यमेव च सहनशीलता स्नेहः सर्वजनेषु वर्धताम् सत्सङ्गे दिव्यसम्बन्धात् ब्रह्मणः परब्रह्मणः सर्वेषां जायतां दार्ढ्यं निर्दोषदिव्यभावयोः अक्षररूपतां सर्वे सम्प्राप्य स्वात्मनि जनाः प्राप्नुयुः सहजानन्दे भक्तिं हि पुरुषोत्तमे माघस्य शुक्लपञ्चम्यामारब्धमस्य लेखनम् पवित्रे विक्रमाब्दे हिरसर्षिखद्विसम्मिते चैत्रशुक्लनवम्यां च स्वामिनारायणप्रभोः तच्च सम्पूर्णतां प्राप्तं दिव्यजन्ममहोत्सवे उपास्य सहजानन्दहरये परब्रह्मणे मूलाक्षरगुणातीतानन्दाय स्वामिने तथा भगतजी महाराज साक्षात् विज्ञानमूर्तये यज्ञपुरुषदासाय सत्यसिद्धान्तरक्षिणे वात्सल्यार्द्रात्मने नित्यमानन्दब्रह्मयोगिने विश्ववन्द्यविनम्राय गुरवे प्रमुखाय च अञ्जलिः शास्त्ररूपोऽयं सानन्दं भक्तिभावतः अर्प्यते प्रमुखस्वामी जन्मशताब्दिपर्वणि तनोतु सकले विश्वे परमानन्दमङ्गलम् स्वामिनारायणः साक्षादक्षरपुरुषोत्तमः इति परब्रह्म स्वामिनारायणप्रबोधिताग्नोपासनसिद्धान्तनिरूपकम्
प्रकटब्रह्मस्वरूप श्रीमहन्तस्वामिमहाराजैः स्वहस्ताक्षरैर्गुर्जरभाषया लिखितं महामहोपाध्यायेन साधुभद्रेशदासेन च संस्कृतश्लोकेषु निबद्धं सत्सङ्गदीक्षेति शास्त्रं सम्पूर्णम्।